अधिकजनाः कृपया अवधानं यच्छन्तु। रेल् संख्या 1903 कर्णावतीतः ऋषिकेशं गच्छन् यावत् दिल्ली हरिद्वार मार्गेण अक्षरम् एक्स्प्रेस् रेल्यानं शीघ्रमेव पञ्चममञ्चे आगमिष्यति। अरे रेल्यानम् आगतम्, आगच्छन्तु गच्छामः। पश्य पश्य, वृक्षाः पृष्ठतः धावन्ति। न वृक्षाः न धावन्ति, रेल्यानं धावति। नमस्ते महोदय, भवान् कुत्र गच्छति? अहं हरिद्वारं गच्छामि। हरिद्वारे किं करोति? गङ्गा स्नानं करोमि, देवालयं गमिष्यामि। अहमपि पितामहेन सह गमिष्यामि। अस्तु अस्तु। हरि ओं महोदय, भवान् कुत्र गच्छति? अहं ऋषिकेशं गच्छामि। ऋषिकेशे किम् अस्ति? ऋषिकेशे योगकेन्द्रम् अस्ति। तत्र प्राणायामं योगासनं च करिष्यामि। आरोग्याय सम्यक् भविष्यति। उत्तमम्। मम भ्राता योगे निद्रां करोति। चायं 10 रूप्यकाणि, उष्णं चायम्, आर्द्रकचायं, चायं। चायद्वयं ददातु। 20 रूप्यकाणि। अस्तु, स्वीकरोतु। धन्यवादः। चायं। मम समीपे फलानि सन्ति, सर्वे स्वीकुर्वन्तु। धन्यवादः। अरे राक्षसः! न अहं राक्षसः न, अहं टिकेट् राक्षसः। यस्य चीटिका नास्ति तेषां कृते एव अहं राक्षसः। सर्वे कृपया टिकेट् दर्शयन्तु। समोसा, उष्ण समोसा, मुखे जलकृत् समोसा। अम्बा, मम कृते क्रीणातु कृपया, स्वादिष्टं दृश्यते। मास्तु रे, अहं गृहात् रोटिकाम् आनीतवती, तां ददामि, खादतु। मास्तु अम्बा, समोसामेव क्रीणातु। अस्तु, कोलाहलं मा कुरुता, अहं समोसां क्रीणामि। एकस्य कृते कियत् धनं? 10 रूप्यकाणि। अस्तु, समोसा 3 यच्छतु। अस्तु महोदय। जलं, शीतलं जलं पिब, दीर्घयात्रा सुखम्। जलं। एका जलकूपी ददातु। स्वीकरोतु। धन्यवादः। जलं, शीतलं जलम्। इदानीं मम स्थानम् आगतं, सर्वेषां शुभं भवतु। राम सर्वेभ्यः। राम। अहम् एकं प्रश्नं पृच्छामि। अस्तु, पृच्छतु। वृक्षे 10 पक्षिणः सन्ति। एकं शिलाखण्डं क्षिपामि, एकः पक्षी पतति। तर्हि कति पक्षिणः वृक्षे सन्ति? 9 पक्षिणः। न शिलाखण्डं दृष्ट्वा सर्वे पक्षिणः पलायनं कुर्वन्ति, एकः अपि न भवति। अस्तु, इदानीं ऋषिकेशः आगतः, अन्तिमविरामः। आगच्छन्तु, सर्वे गच्छामः। राम, पुनर्मिलामः। अस्य नाटकस्य सन्देशः अस्ति, जीवनं रेल् यात्रा इव, गन्तव्यं विभिन्नं, किन्तु यात्रायां वयं सर्वे सहयात्रिकाः।
ಧನ್ಯವಾದಾः. अस्मिन् नाटके भागं गृहीतवन्तः अस्मिन् नाटके भागं गृहीतवन्तः बालाः श्रिया, दीक्षिता, प्रत्युषः, ओंकारः, आदिशः, सान्वी, शर्वः, भार्गवः, गगनः, विराटः, साकेतः, संकल्पः. एतस्य नाटकस्य निर्देशनं कृतवत्यः भगिन्यः सावित्री भगिनी, वाणी भगिनी, मंजुळा भगिनी च. धन्यवादाः.